राजयोगः अष्टांगयोगः पतंजलि योगसूत्रः विरचित प्रस्तुति प्रवाचक इंदुकूरि शिवशंकर राजः योग शिक्षक एवं चिकित्सक इंदुकूरि योगः प्रथमाध्यायः समाधिपादः अथ योगानुशासनम् योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुस्वरूपेऽवस्थानम् वृत्तिसारूप्यमितरत्र वृत्तय पञ्चतयः क्लिष्टा क्लिष्टः प्रमाणविपर्ययविकल्पनिद्रास्मृतयः प्रत्यक्षानुमानागमः प्रमाणानि विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्ययालम्बनातमो वृत्तिर्निद्रा अनुभूतविषया सम्प्रमोषस्मृतिः अभ्यासवैराग्याभ्यां तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यसत्कारासेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम् तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्कविचारानन्दास्मितारूपानुगमात्यं प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वसंस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानां श्रद्धा वीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषाम् तीव्रसंवेगनामासन्नः मृदुमध्यादिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा क्लेशकर्मविपाकाशयैरपरामृष्टपुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजम् स एष पूर्वेषाम् अपि गुरुः कालेनानवच्छेदात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनम् ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च व्याधिस्त्यानसंशयप्रमादालस्या विरतिभ्रान्तिदर्शनालब्धभूमिकत्वानवस्थितत्वानि चित्तविक्षेपास्तेन वान्तरायाः दुःखधौर्मनस्याङ्गमे जयत्वश्वासप्रश्वासा विक्षेपसह भुवः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्री करुणामुदितोपेक्षानां सुखदुःखपुण्यापुण्यविषयाणां भावनादश्चित्तप्रसादनम्
प्रच्छर्दनविधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धिनी विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तम् स्वप्ननिद्राज्ञानलम्बनं वा यथा विमतध्यानाद्वा परमाणुपरममहत्त्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्येव मानेर्गृहीतृग्रहणग्राह्येषु तत्तदञ्जनता समापत्तिः तत्र शब्दार्थज्ञानविकल्पैः सङ्कीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्ये वार्धमात्रनिर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं चालिङ्गपर्यवसानम् ता एव सबीजसमाधिः निर्विचारवैशारध्येऽध्यात्मप्रसादः ऋतं भरा तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्याम् अन्यविषया विशेषार्थत्वात् तज्जः संस्कारोऽन्यसंस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधानिर्बीजः समाधिः एतत् समाधिपादः द्वितीयोऽध्यायः साधनपादः तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः समाधिभावनार्थक्लेशतनूकरणार्थश्च अविद्यास्मिता रागद्वेषाभिनिवेशा पञ्चक्लेशाः अविद्याक्षेत्रम् उत्तरेषां प्रक्षुब्धतनुविच्छिन्नोद्धाराणाम् अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्मा ख्यातिरविद्या दृग्दर्शनशक्तो रेखात्मतेवास्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथा रूढोऽभिनिवेशः ते प्रतिप्रसवहेया सूक्ष्माः ध्यानहेयास्तद्वृत्तयः क्लेशमूलकर्माशयो दृष्टादृष्टजन्मवेदनीयः सति मूले तद्विपाको ज्यात्यायुर्भोगाः तेह्लादपरितापफला पुण्यापुण्यहेतुत्वात् परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वं विवेकिनः हेयदुःखमनागतम् द्रष्टुदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् विशेषाविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि द्रष्टादृशिमात्रः शुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणतत्त्वात्
स्वस्वामि शक्त्यो स्वरूपलब्धिहेतुः संयोगः तस्य हेतुरविद्या तदभावात् संयोगाभागोहनं तदृशे कैवल्यम् विवेकख्यातिरविप्लवहानोपायः तस्य सप्तदा प्रान्तभूमिप्रज्ञा योगांग अनुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्याते यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयोष्टावङ्गानि अहिंसा सत्यास्थेय ब्रह्मचर्या परिग्रह यमाः जाति देश काल समयानवच्छिन्ना सार्वभौमा महाव्रतम् शौच संतोष तपस्वाध्यायेश्वर प्रणिधानानि नियमाः वितर्कवादने प्रतीक्ष भावनम् वितर्काहिंसा दयकृतकारितानुमोदिता लोभ क्रोध मोह पूर्वका मृदुमध्यादिमात्रा दुःख ज्ञानानन्तफला इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्मकतन्ता सम्बोधः शौचात् स्वाङ्गजुगुप्सा परैरसंसर्गः सत्त्वशुद्धिसौमनस्यैकाग्रेन्द्रियजयात्मदर्शनयोग्यत्वानि च सन्तोषाधनुत्तमसुखलाभः कायेन्द्रसिद्धिरशुद्धिक्षयतपसः स्वाध्यायादि इष्टदेवता संप्रयोगः समाधिसिद्धिरीश्वर प्रणिधानात् स्थिरसुखमासनम् प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् ततो द्वन्द्वानभिघातः तस्मिन् सति श्वासप्रश्वासयोर्गतिविच्छेदः प्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसंख्याभिपरिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपी चतुर्दः ततः क्षीयते प्रकाशावरणम् धारणासु च योग्यता मनसः स्वविषया संप्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः ततः परमावास्यतेन्द्रियाणाम् एतत् साधनपादः तृतीयोऽध्यायः विभूतिपादः देशबन्धश्चित्तस्य धारणा तत्र प्रत्यय एकतानता ध्यानम् तदेवार्धमात्र निर्भासं स्वरूपशून्यमिव समाधिः त्रयम् एकत्र संयमः तज्जया प्रज्ञालोकम् तस्य भूमिषु विनियोगः त्रयमन्तरङ्गं पूर्वेभ्यः तदपि बहिरङ्गं निर्बीजस्य व्युत्थाननिरोधसंस्कारयोरविभव प्रादुर्भावो निरोधक्षणचित्तान्वयो निरोध परिणामः
तस्य प्रशान्तवाहिता संस्कारात् सर्वार्धतैकाग्रतयोक्षयोदयो चित्तस्य समाधिपरिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययुचित्तस्यैकाग्रतापरिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्था परिणामा व्याख्याता शान्तोदिताव्यपदेशधर्मानुपाती धर्मी क्रमान्यत्वं परिणामन्वत्वे हेतुः परिणामत्रयसंयमाधतीतानागतज्ञानम् शब्दार्थप्रत्ययानाम् इतरेतराध्यासात् संकरस्तत्प्रविभागसंयमात् सर्वभूतऋतज्ञानम् संस्कारसाक्षात्करणात् पूर्वजातिज्ञानम् प्रत्ययस्य परचित्तज्ञानम् न च तत्सालम्बनं तस्या विषयीभूतत्वात् कायरूपसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुप्रकाशासंप्रयोगेऽन्तर्धानम् एतेन शब्दाद्यन्तर्धानामुक्तम् सोपक्रमं निरुपक्रमं च कर्म तत्संयमात् अपरान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रवृत्त्या लोकन्यासात् सूक्ष्मव्यवहितविप्रतृष्टज्ञानम् भुवनज्ञानं सूर्ये संयमात् चन्द्रे ताराव्यूहज्ञानम् ध्रुवे तद्गतिज्ञानम् नाभिचक्रे कायव्यूहज्ञानम् कण्ठकूपे क्षुत्पिपासानिवृत्तिः कूर्मनाढ्यां स्थैर्यम् मूर्धाज्योतिषिसिद्धदर्शनम् प्रतिबाध्वा सर्वम् हृदये चित्तसंवित् सत्त्वपुरुषयोरत्यन्ता सङ्कीर्णयो प्रत्यया विशेषो भोगपरार्धत्वात् स्वार्धसंयमात् पुरुषज्ञानम् ततः प्रातिभश्रावणवेदनादर्शा स्वादवार्ता जयन्ते ते समाधा उपसर्गा व्युत्थाने सिद्धयः बन्धकारणशैथिल्यात् प्रचारसंवेदनाच्च चित्तस्य परशरीरावेशः उदानजयाजलपङ्ककण्टकादिष्वशङ्ग उत्क्रान्तिश्च समानजया ज्वलनम् श्रोत्राकाशयोः सम्बन्धसंयमा दिव्यं श्रोत्रम् कायाकाशयोः सम्बन्धसंयमा लघुतूलसमापत्तेश्चाकाशगमनम् बहिर्कल्पिता वृत्तिर्महाविदेह ततः प्रकाशावरणक्षयः स्थूलस्वरूपसूक्ष्मान्ययार्धवत्त्वसंयमाद्भूतजयः ततोऽनिमादिप्रादुर्भावकायसम्पत्तधर्मानभिघातस्य रूपलावण्यबलवज्रसंहनानत्वानीकायसम्पत् ग्रहणस्वरूपास्मितान्वद्यार्धवत्त्वसंयमादिन्द्रियजयः ततो मनोजवित्वं विकरणभावप्रधानजयश्च सत्त्वपुरुषान्यताख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञतृत्वं च तद्वैराग्यादभिदोषबीजक्षये कैवल्यम्
स्थान्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनरानिष्टत्प्रसङ्गात् क्षणतत्रमयो संयमात् विवेकजं ज्ञानम् जातिलक्षणदेशैरन्यता नवच्छेदात् तुल्यमोस्तत्प्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषयमक्रमं चेति विवेकजं ज्ञानम् सत्त्वपुरुषयो शुद्धिसाम्ये कैवल्यमिति एतत् विभूतिपादः चतुर्थोऽध्यायः कैवल्यपादः जन्मौषधिमन्त्रतपः समाधिजा सिद्धयः जात्यन्तरपरिणामप्रकृत्या पुरात् निमित्तमप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवतु निर्माण्यचित्तान्यस्मितामात्रात् प्रवृत्तिभेदे प्रयोजकं चित्तमेकमनेकेषाम् तत्र ध्यानजमनाशयम् कर्मा शुक्ला कृष्णं योगिनस्त्रिविधमितरेषाम् ततस्तद्विपाकानुगुणानामिवाभिव्यक्तिर्वासनानाम् जातिदेशकालव्यवहितानामप्यान्नन्तर्यं स्मृतिसंस्कारयोरेकरूपत्वात् तासामानाधित्वं चाशिशो नित्यत्वात् हेतुफलाश्रयालम्बनैः साङ्गृहीतत्वात् येषामभावे तदभावः अतीतानागतं स्वरूपतोऽस्त्यद्वभेदाधर्माणाम् ते व्यक्तं सूक्ष्मगुणात्मानम् परिणामैकत्वात् वस्तुतत्त्वम् वस्तुसाम्ये चित्तभेदात् तयोर्विभक्तपन्थाः न चैकचित्ततन्त्रं वस्तु तदप्रमाणकं तदा किं स्यात् तद् उपरागापेक्षित्वात् चित्तस्य वस्तु ज्ञाताज्ञातम् सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभो पुरुषस्य परिणामित्वात् न तत्स्वाभासं दृश्यत्वात् एकसमये चोभयानवधारणम् चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसङ्गस्मृतिसङ्करश्च चितेरप्रतिसङ्क्रमायास्तदाकारपत्तो स्वबुद्धिसंवेदनम् द्रष्टुदृश्ययोरुपरक्तं चित्तं सर्वार्धम् तद् असङ्ख्येया वासनाभिचित्रमपि परार्धं संहत्यकारित्वात् तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तम् तदा विवेकनिम्नं कैवल्यप्राग्भारं चित्तम् तच्चिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषां क्लेशवदुक्तम् प्रसङ्ख्यानेऽप्यकुसीधस्य सर्वथा विवेकख्यातेर्धर्ममेघसमाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलापेतस्य ज्ञानस्यान्यन्त्याज्ञेयमल्पम् ततः कृतार्थानारिपरिणामक्रमसमाप्तिर्गुणानाम् क्षणप्रतियोगी परिणामापरान्तनिर्ग्राह्यक्रमः
पुरुषार्थशून्यानां गुणानां प्रतिप्रसव कैवल्यं स्वरूप प्रतिष्ठावाचिति शक्तिरिति एतत् कैवल्यपादः पतञ्जलि योगसूत्रः परिसमाप्तः।